उवाच। शृणु देवि प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। नाकवचम् नार्गलास्तोत्रम् कीलकम् न रहस्यकम् नासूक्तम् नापि ध्यानम् च नान्यासो न च वाचनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत्। अतिगुह्यतरम् देवि देवानामपि दुर्लभम् गोपनीयम् प्रयत्नेन स्वयोनेव पार्वती। मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम् पाठमात्रेण संसिध्ये कुञ्जिकास्तोत्रमुत्तमम्। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे। ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डायै विच्चे। ज्वल हं सं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनि नमः कैटवहारिण्यै नमस्ते महिषादिनि नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनि। जागृतम् हि महादेवि जपम् सिद्धम् कुरुष्व मे। ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तु ते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यम् नमस्ते मन्त्ररूपिणी। धां धीं धूं दुर्जटेः पत्नी वां वीं ओं वागधीश्वरी क्रां ह्रीं क्रूं कालिका देवी शां श्रीं शूं मे शुभं कुरु। हुं हुं हुंकाररूपिण्यै जं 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 जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। अं कं चं टं तं पं यं शं वीं धूं ऐं वीं हं शं धियाग्रं धियाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। वां ह्रीं ओं पार्वती पूर्णा खां ह्रीं हुं खेचरी तथा सां श्रीं सूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् गोपितम् रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठे न तस्य जायते सिद्धि ररण्ये रोदनं यथा।